ॐ शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शमिन्द्रा सोमा सुविताय शय्योः शन्न इन्द्रा पूषणा वाजसात ॐ शन्नो भगः शमुनः शंसो अस्तु शन्ना पुरन्धी शमुसन्तुरायः शन्ना सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पुरुजातो अस्तु ॐ शन्नो धाता शमुधत्तानो अस्तु शन्न उरोचि भवतु स्वधाभिः शं रोदसी बृहति शन्नो अद्रि शन्नो देवानां सुहवानि सन्तु ॐ शन्नो अग्निज्योतिरनीको अस्तु शन्नो मित्रावरुणा वश्विनाशं शन्ना सुकृतां सुकृतानि सन्तु शन्नैशिरो अभिवातु वातः ॐ शन्नो द्यावा पृथिवी पूर्वहोतौ शमन्तरिक्षं दृशयेनो अस्तु शन्नवोषधिर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः ॐ शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणः सुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वष्टाग्नाभिरिह शृणोतु ॐ शन्ना सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणा शमुसन्तु यज्ञाः वितयो भवन्तो शन्ना प्रस्वा शंवस्तु वेदिः ॐ शन्ना सूर्यवरुचक्षा उदेतो शन्न चतस्रा प्रदिशो भवन्तो शन्ना पर्वता ध्रुवयो भवन्तो शन्नः सिन्धवा शमुसद्वापः ॐ शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुदा सक्काः शन्नो विष्णो शमुपूषानो अस्तु शन्नो भवित्रं शंवस्तु वायुः ॐ शन्नो देवा सविता त्रायमाणः शन्नो भवन्तोषसो विभातिः शन्ना पर्जन्यो भवतु प्रजाभ्यः शन्ना क्षेत्रस्य पतिरस्तु शम्भुः ॐ शन्नो देवा विश्वदेवा भवन्तो शं सरस्वती साधीभिरस्तु शमभिषातः शमुरातिशातः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः ॐ शन्ना सत्यस्य पतयो भवन्तो शन्नो अर्वन्ता शमुसन्तु गावः शन्नरुभवा सुकृतासु अस्ताः शन्नो भवन्तु पितरो हवेषु ॐ शन्नो अजयेकपादेवो अस्तु शन्नो हिर्बुध्यः शं समुद्रः शन्नो अपानपातेरुरस्तु शन्ना वृष्णिर्भवतु देवगोपा ॐ इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शन्नो वातापवतां शन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु ॐ महानिशं भवन्तु नः शं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नी भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा पूषणा वाजसातौ शमिन्द्रा सोमा सुविताय शय्योः ॐ शन्नो देवीरभिष्टया आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः ॐ द्यौः शान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापा शान्तिरोषधया शान्तिः वनस्पतया शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि ॐ तच्चक्षुर्देवहितं पुरस्तात्
रुद्रमुच्चरत् पश्येम शरदा शतं जीवेम शरदा शतं शृणुयाम शरदा शतं प्रब्रवाम शरदा शतमधीनाः स्याम शरदा शतं भूयश्च शरदा शता ॐ यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ॐ यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्न हृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु ॐ यस्मिन् ऋचः सामयजोषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् चित्तं सर्वमोतं प्रजानां तन्मे मनः ॐ सुशारधीरश्वानि वयन्मनुष्यानि नीयते भीषुभिर्वाजिनैव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ सनः पवस्व शङ्गवे शञ्जनाय शमर्वते शं राजन्नौषधीभ्यः ॐ अभयं नः करत्यन्तरिक्षमभयं द्यावा पृथिवी उभे मे अभयं पश्चादभयं पुरस्तादुत्तरादधरादभयं नो अस्तु ॐ अभयं मित्रादभयममित्रादभयं जातादभयं परोक्षात् अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु इति शान्तिकरणमन्त्राः सङ्कल्पः ॐ तत्सत् अद्य ब्राह्मणः दिवसः द्वितीयप्रहरे उत्तरार्धे श्वेतवारः कल्पे सप्तमे वैवस्वते मन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे आर्यावर्ते पुण्यभूमौ मेरोः दक्षिणदिग्भागे कृष्णा गोदावर्योः नद्योः मध्यदेशे त्रिलिङ्गदेशे इंदूर महामंडले आर्मूर मंडले अंकापुर ग्रामे कोदुटू सदानंद रेड्डी वृद्धाश्रमे यज्ञमंडपे महाजन सन्निधौ अस्मिन् वर्तमान व्यवहारिक चांद्रमाने स्वस्ति श्री विश्वावसुनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपद मासे कृष्णपक्षे प्रतिपदायां शुभतिथौ सोमवासरे सायंकाले एवं विशेषण विशिष्टायां शुभवेलायां महर्षि गोत्रोत्पन्नः प्रवीण भार्गव नामहं धर्मार्थकाममोक्षाणाम् आयुरारोग्य ऐश्वर्याणां भक्तिज्ञानवैराग्याणां सिद्ध्यर्थं सुख शान्ति सौभाग्य संक्षेम समृद्धि अभय विजय सिद्ध्यर्थं दैनन्दिनं सायंकालिकं देवयज्ञं कारयितुं भवन्तं वृणे। ॐ अमृतोपस्तरणमसि स्वाहा ॐ अमृताभिधानमसि स्वाहा ॐ सत्यं यशः श्रीर्मयि श्रीः श्रेतां स्वाहा ॐ वामास्येस्तु ॐ न सोमे प्राणोऽस्तु ॐ अक्ष्णोर
चक्षुरस्तु ॐ कर्णयोर्मे श्रोत्रमस्तु ॐ बाहो मे बलमस्तु ॐ भूर्भुवस्सुः ॐ अरिष्टानि मेघानि तनोस्तन्वा मे सह सन्तु। अथ ईश्वर स्तुति प्रार्थनोपासन मंत्राः। ॐ विश्वानि देव सवितर्दुरितानि परासुवा यद्भद्रं तन्नासुवा। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकासीत् सदाधार पृथिवीं व्यामुते मां कस्मै देवाय हविषा विधेम। ॐ यात्मदा फलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। ॐ यः प्राणतो निमिषतो महीत्वैकैद्राजा जगतो बभूव य ईशे यस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। ॐ येन द्यौरुग्रा पृथिवी च दृढा येन स्वः सवितं येन नागः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीनाम्। ॐ सनो बन्धुर्जनिता सविदाता धामानि वेद भुवनानि विश्वा यत्र देवामृतमानशाना श्रुते ये धामन्नध्यैरयन्ता। ॐ अग्नेनय सुपधाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोद्यस्मज्जुहुरानमेनो भूयिष्ठान्ते नम उक्तिं विधेम। इति स्तुति प्रार्थनोपासन मंत्राः।